જય શ્રી સ્વામિનારાયણ. આવો સૌ સાથે મળી ઘરે બેઠા લાભાન્વિત થઈએ. આપણ સર્વેને ભગવાન શ્રી હરિમાં પ્રીતિ થાય, તેમના સ્વરૂપની દ્રઢતા થાય, આપણું જીવન ધર્મ જ્ઞાન વૈરાગ્ય ભક્તિથી સભર બને અને ભગવાન શ્રી હરિની પ્રસન્નતાના પાત્ર બનીએ. તેમજ વિશ્વ શાંતિ અને કોરોના મહામારી નિવારણ અર્થે તીર્થધામ સરદારને આંગણે ઉજવાય શ્રી સ્વામિનારાયણ સંપ્રદાયના મહાન ગ્રંથરાજ શ્રીમદ સત્સંગી જીવન હોમાત્મક યજ્ઞ અનુષ્ઠાન પૂજ્ય સદ્ગુરુ સ્વામી શ્રી નિત્ય સ્વરૂપદાસજીના પાવન સાનિધ્યમાં વિદ્વાન સંતો દ્વારા સંસ્કૃત શ્લોક ગાન સાથે શાસ્ત્રોક્ત વેદોક્ત વિધિ સહ યોજાયેલ દ્વિમાસિક પાઠ પારાયણને માણીએ અને આપણે ઘરે બેઠા પુષ્પ અક્ષત વડે આહુતિ આપી. હરિ ઓમ સહસ્ર શીર્ષા પુરુષઃ સહસ્રાક્ષઃ સહસ્રપાત સભૂમિકૌ સર્વત્ય સ્પૃતપાત્યતિષ્ઠદશાંગુલમ પુરુષ એવેતકૌ સર્વં યદ્ભૂतं જશ્ચ ભાવ્યમ ભૂતામૃતત્વશેષાનો જતન્નેનાતિરોહતિ એતાવાનસ્ય મહિમા તો જાયાશ્ચ પુરુષઃ પાદોસ્ય વિશ્વાભૂતાનિ ત્રિપાદસ્યામૃતં દિવિ ત્રિપાદોર્ધ્વ ઉદેત પુરુષઃ પાદોસ્યેહા ભવત પુનઃ તતો વિખ્વં વ્યક્રામત્સાશનાનશને અભિ તતો વિરાડ જાયત વિરાજો અધિપુરુષઃ સજાતો અત્યરિષ્ટત પશ્ચાદ ભૂમિમતો પુરઃ તસ્માદ્ધગ્યાત સર્વહૂતઃ સંભૃતં પ્રિખદાજ્યમ પશુંસ્તાશ્ચક્રે વાયવ્યાનારણ્ય ગ્રામ મયા કૃષ્ણેન નિહતાઃ સાર્જુનેન રણેષુ યે પ્રવર્તયિષ્યન્ત્યસુરા સ્થિત્વધર્મં યદાક્ષિતો ધર્મદેવા તદા ભક્તાદ અહં નારાયણો મુનિઃ જનિષે કૌશલે દેશે ભૂમો હિ સામગો દ્વિજઃ મુનિશાપાનૃતાં પ્રાપ્તા નૃષિંસ્તાત તથોદ્ધવમ તતો વીતાસુરેભ્યોऽહં સદ્ધર્મં સ્થાપયન્ન જ સદ્ધર્મં સ્થાપયન્ન જ. બોલો સ્વામિનારાયણ ભગવાનની જય. શ્રી હરિકૃષ્ણ મહારાજની જય. શ્રી રાધારમણ દેવની જય. શ્રી લક્ષ્મીનારાયણ દેવની જય. શ્રી નરનારાયણ દેવની જય. શ્રી ગોપીનાથજી મહારાજની જય. શ્રી મદન મોહનજી મહારાજની જય. શ્રી કષ્ટભંજન દેવની જય. અથ દ્વિતીય પ્રકરણે એકોનચત્વારિંશોऽધ્યાયः. શ્રી નારાયણ મુનિરુવાચ સ્વામિનારાયણાય સ્વાહા. ભૂપપૃષ્ટં ત્વયા સાધુ બ્રાહ્મણેષ્વાદરોऽસ્તિ તે અતોહં કથયામિ ત્વાં ચરિત્રં ભુભુજામપી. સ્વામિનારાયણાય સ્વાહા. સંતોષકા બ્રાહ્મણાનાં ભૂરિદાનૈઃ સહસ્રશઃ આસન્નૃપતયો ભૂમૌ વંશયોઃ સૂર્યસોમયોઃ. સ્વામિનારાયણાય સ્વાહા. કથા ન શક્યા સર્વેષાં વક્તું વર્ષશતૈરપી અથ સંક્ષેપેતઃ કિંચિત કેશાચિત ચરિतं બ્રુવે. સ્વામિનારાયણાય સ્વાહા. મરુત્તો નામ નૃપતિઃ આસીत् બ્રાહ્મણ પૂજકઃ
यस्यायुर्महायज्ञे सेन्द्रादेवः सहर्षिभिः स्वामिनारायणाय स्वाहा यस्मै पस्पर्ध देवेन्द्रो गुरुस्तत्प्रीतये च यं यज्ञं मा कुर्विति प्राह संवर्तो याजयत्ततः स्वामिनारायणाय स्वाहा यस्य यज्ञे दिव्यरूपा विश्वे देवः सभासदः मरुतः परिवेष्टारः साध्यश्च सन्महात्मनः स्वामिनारायणाय स्वाहा नाशकं दक्षिणावोढुं यद्यज्ञे ब्राह्मणा अपि अकृष्टपच्या पृथ्व्यासीद् अस्मिन् राज्यं प्रशासति स्वामिनारायणाय स्वाहा तथा सुहोत्रो नृपतिर्द्विजभक्तः पुराभवत् यद्राष्ट्रे मघवावर्षत् सुवर्णं परिवत्सरं स्वामिनारायणाय स्वाहा अन्वर्थाख्या वसुमती नद्यः स्वर्णाम्बुमण्डितः नक्रकूर्मादिभिर्हेमेर्युक्तास्तस्मिन् नृपते भवन् स्वामिनारायणाय स्वाहा सौवर्णान् पातितान् दृष्ट्वा मघो नामकरादिकान् चक्रेऽर्थिसाच्च तद्द्रव्यं यो नृपः सर्वमेव हि स्वामिनारायणाय स्वाहा तथाङ्गाख्यो भवद्राजा यो यज्ञे दक्षिणा ददो लक्षमश्चांस्तथा कन्या लक्षं हेम परिष्कृतः स्वामिनारायणाय स्वाहा लक्षं धेनुर्वृषान् लक्षं स्वर्णमालाद्यलङ्कृतान् ददौ विष्णुपदे चन्द्रं सोमे नातर्पयन् नृपः स्वामिनारायणाय स्वाहा चक्रे यज्ञान् शतं चैव प्रीणयन् ब्राह्मणान् सुरान् अप्रमतो विनीतश्च ब्राह्मणाज्ञानुपालकः स्वामिनारायणाय स्वाहा यदङ्गः प्रददौ वित्तं सोमसंस्थासु सप्तसु न जातो जनिता चान्यः पुमान् यस्तत्प्रदास्यति स्वामिनारायणाय स्वाहा शिबिरोशिनरश्चासीत् पूर्वं राजातिधार्मिकः रथघोषेण यः पृथ्वीं चर्मवत्समवेष्टयत् स्वामिनारायणाय स्वाहा जैत्रेणैकरथेनैव दिशो जित्वा स्वयं च यः एकच्छत्रां महिं चक्रे ब्रह्मण्यश्चात्युदारधीः स्वामिनारायणाय स्वाहा यावद्भुवि गवाश्चादि तत्सर्वमददाकृतो नवोढायद्धुरां कोऽपि राजेत्याह प्रजापतिः स्वामिनारायणाय स्वाहा तथा सिद्भरतो राजा दोष्यन्तिर्भूरिविक्रमः योऽश्वमेधसहस्रेण राजसूयशतेन च स्वामिनारायणाय स्वाहा इजे विस्मापयन् देवान् ददावतुलदक्षिणः यज्ञेषु बद्वशो यस्य ब्राह्मणा गाविभेजिरे स्वामिनारायणाय स्वाहा रत्नानि कर्माय ददौ यः पद्मानां सहस्रकं खम्मर्त्य इव बाहुभ्यां को राजाप्नोति तद्यशः स्वामिनारायणाय स्वाहा तथा भगीरथो राजा पूर्वमासीच्च यत्कृतो पीत्वा सोमं मदोत्सिक्तो जिज्ञ इन्द्रोऽसुरान् बहून् स्वामिनारायणाय स्वाहा यो हेमभूषिताः कन्या ददौ यज्ञेषु लक्षः सर्वारथगतः कन्याश्चतुरश्वाशते रथाः स्वामिनारायणाय स्वाहा शतं शतं प्रतिरथं गजा हेमविभूषणः गजं गजं चानुहयः सहस्रं प्रतिवाजि च स्वामिनारायणाय स्वाहा व्यतरद्गोसहस्रं यो यश्च तप्त्वा महत्तपः गंगां पित्रर्थमानिन्ये ख्याता भागीरथीति सा स्वामिनारायणाय स्वाहा तथा दिलीपो राजा सिद्ध्यत्पुरोधा प्रतिक्रतुः सहस्रं वारणान् हेमान् दक्षिणां प्राप्तवान् किल स्वामिनारायणाय स्वाहा सौवर्णे यन्महायूपे न नृतुर्देवगायकाः जगुश्च षट्सहस्राणि यद्गीतेनावृतं जगत् स्वामिनारायणाय स्वाहा नाजिर्यन्तत्रयः शब्दा दिलीपस्य निवेशने स्वाध्याय घोषोऽध्याघोषो दीयतामिति च ध्वनिः स्वामिनारायणाय स्वाहा ददौ यश्च महायज्ञे वसुधां वसुसम्भृतां ब्राह्मणेभ्यो महाबाहुर्भूतलं स्वश्चकारयः स्वामिनारायणाय स्वाहा मान्धातासीत् तथा राजा पृष्यद्याज्य समुद्भवः युवनाश्चोदरा जातस्त्रैलोक्यविजयी पुरा स्वामिनारायणाय स्वाहा देवैरुक्ते मातृभावात् कं धास्यत्ययमित्यथ मां धात्येत्याह मघवा मां धाताख्यस्ततो भवत् स्वामिनारायणाय स्वाहा योऽश्वमेघसहस्रेण राजसूयशतेन च
ईजे तत्र ददो मत्स्यान् हेमान्द्रोहित संज्ञितान् स्वामिनारायणाय स्वाहा शतयोजन दीर्घांश्च तुङ्गाश्चाप्येकयोजनं यश्च सर्वान् नृपान् जिज्ञे त्रासयद्रावणादिकान् स्वामिनारायणाय स्वाहा यावत् सूर्य उदेति स्म यावच्च प्रतितिष्ठिति सर्वं तद्यौवनाश्चस्य मान धातुः क्षेत्रमुच्यते स्वामिनारायणाय स्वाहा तथा ययाति राजा सिद्ध्यः सहस्रं क्रतून् पुरा चक्रशतं वाजपेयान् जिज्ञे पृथ्वीं ससागरां स्वामिनारायणाय स्वाहा शम्यापातो भवेद्याव दन्तरेण च तावता पुरो महिं चित्रां चक्रे यः क्रतुवेदिभिः स्वामिनारायणाय स्वाहा तर्पयामास यो विप्रान् त्रिभिः काञ्चनपर्वतैः जघ्ने दैत्यान् मृधे चान्ते त्यक्त्वा राज्यं वनं गतः स्वामिनारायणाय स्वाहा तथाम्बरीशो राजा सिद्ध्यो युयोज पुरा नृपान् अयुतं यज्वनो विप्रा तीर्थाथ्यं स्वमहामखे स्वामिनारायणाय स्वाहा ददौ यथेष्टं विप्रेभ्यो दक्षिणा विविधाश्रयः यत्प्रसादेन भूपालाः प्राप्ता मुक्तिं सहस्रशः स्वामिनारायणाय स्वाहा शशिबिन्दुर्नृपाशासि लक्षं यस्या भवन् स्त्रियः दशलक्षं च तनया धन्विनो हेमकण्टकः स्वामिनारायणाय स्वाहा शतं कन्या राजपुत्रम् एकैकं पृथगन्वयुः कन्यां शतं नागाः प्रतिनागं शतं वृथाः स्वामिनारायणाय स्वाहा शतमश्वः प्रतिरथं प्रत्यष्टं गोशतं तथा एतद्धनं ब्राह्मणेभ्यो योऽश्वमेघे ददो मखे स्वामिनारायणाय स्वाहा गयश्चाभूनृपो वर्षशतं यो हुतशेषभुक् वह्निर्वरेण चाक्षीण वित्तः श्राद्धश्च सत्यवाक् स्वामिनारायणाय स्वाहा दर्शे च पौर्णमासे च चातुर्मास्ये पुनः पुनः अजयद्धयमेघेन सहस्रं परिवत्सरान् स्वामिनारायणाय स्वाहा गवां लक्षं ब्राह्मणेभ्यो यो ददौ प्रत्यहं नृपः सोमेनातर्पयद्देवान् क्रव्यैः पृत्रीन् धनेद्विजान् स्वामिनारायणाय स्वाहा दशव्याम्यां वाजिमेधे हेमिं भूमिं द्विरायतां ब्राह्मणेभ्यो ददो यश्व गङ्गावालुमिताश्च गाः स्वामिनारायणाय स्वाहा तथासीत् सगरो राजा य एकच्छत्रभूपतिः पुत्रः 60 सहस्राणि यस्यासन् भूरिविक्रमाः स्वामिनारायणाय स्वाहा योऽश्वमेधसहस्रेण तर्पयामास देवतः ब्राह्मणानां कामितानि पूरयामास चोत्सुकः स्वामिनारायणाय स्वाहा यः प्रादात् काञ्चनस्तम्भं प्रासादं स्वस्य शोभनं भृतं हेमोपकरणैर्ब्राह्मणेभ्य विभज्य च स्वामिनारायणाय स्वाहा यः पुत्रैः खनयामास पृथ्वीं परितो नृप यस्य नाम्ना समुद्रश्च सागरत्वमुपागतः स्वामिनारायणाय स्वाहा एवमन्येऽपि बहवो रन्ति देवादयो नृपाः ब्राह्मणप्रीणनाख्याताः प्राप्ता रुद्धिं च दुर्लभां स्वामिनारायणाय स्वाहा अवमानात् ब्राह्मणानां प्रणष्टानुषादयः स्वर्गगा अपि राजानो देवादित्याः सहस्रशः स्वामिनारायणाय स्वाहा कथा विस्तर एतेषां वर्तते भारतादिषु तस्य तात्पर्यमेतद्धि विप्रा पूज्या नृपैरिति स्वामिनारायणाय स्वाहा तस्मान्नित्यं ब्राह्मणानां कुर्वीत प्रीणनं नृपः श्रेयार्थी निर्मदो भूत्वा भ्रश्यत्येवान्यथा श्रियः स्वामिनारायणाय स्वाहा अन्येऽपि ये जनास्ते च ब्राह्मणानां महात्मनां सर्वथा पूजनं कुर्युम् उच्छ्रितास्तु विशेषतः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा इति भूमिपतिं स्वामी निज भक्तं तथा परान् गृहस्थाश्च ब्राह्मणानां शुश्रूषूणमुपादिशत् स्वामिनारायणाय स्वाहा इत्थं स बोधितो राजा जनाः सर्वे च तं प्रभुं मुदान्विता नमस्कृत्य तदाज्ञां शिरसा ददुः स्वामिनारायणाय स्वाहा सुखयित्वा निजजनान् इत्थं तत्र ततो हरिः चैत्र्यां गम्यं तीर्थमिति तानुक्त्वा निर्णयो नृप स्वामिनारायणाय स्वाहा तद्देशलोकैश्च ततोऽनुयातो भक्तैरनेकैर्मुनिभिः परितः उपागमत्सिद्धपदं महात्मा क्षेत्रं पृथिव्यां प्रथितं पवित्रं स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे
मत्स्याह्वयपूरे ब्राह्मणप्रशंसायां मरुत्तादिनृपन् चरित्रनिरूपणनाम 49. स्वामिनारायणाय स्वाहा। अथ द्वितीय प्रकरणे 40. सुव्रत उवाच स्वामिनारायणाय स्वाहा। चक्रे स विधिवत् स्नानं तत्र बिन्दुसरोवरे दानानि दापयामास ब्राह्मणेभ्यो निजाश्रितैः स्वामिनारायणाय स्वाहा। हिरण्यं रजतं मुक्ता वासांस्याभरणानि च अश्वांशताम्रपात्राणि द्विजेभ्यः समदीदपत् स्वामिनारायणाय स्वाहा। ब्राह्मणान् भोजयामास सदन्निर्मनसः प्रियैः अन्यान्नार्थिनश्चापि तोषयामास तत्र सः स्वामिनारायणाय स्वाहा। माधव्यां पौर्णमास्यां च तत्र भूदुत्सवो महान् समेता अभवंस्तत्र नरा नार्यश्च भूरिशः स्वामिनारायणाय स्वाहा। ते च तीर्थविधिं कृत्वा सभायां निशि संस्थितं सरस्वत्यास्तटे वृत्वा निषेधुः सर्वतः प्रभुं स्वामिनारायणाय स्वाहा। विप्रक्षत्रियविट्शूद्रा वर्णिनो गृहिणस्तथा सकलाः साधवश्चासंस्तन्मुखार्पितदृष्टयः स्वामिनारायणाय स्वाहा। प्रतीर्थादावधर्मं स विदन्नथ उत्सिसादयिष्युस्तं च प्राह सर्वान् वचो नृप स्वामिनारायणाय स्वाहा। श्रीनारायणमुनिर्वाच स्वामिनारायणाय स्वाहा। जनाश्च मुनयो यूयं मद्वच शृणुतादरात् सर्वेषां वो हितं वच्मि तैर्थिकानां नृणामहं स्वामिनारायणाय स्वाहा। इदं हि परमं क्षेत्रं तीर्थानामुत्तमं मतं कर्दमेन तपस्तप्तमस्मिन् बिन्दु सरोवरे स्वामिनारायणाय स्वाहा। ब्रह्मणो मानसः पुत्रः कर्दमः स प्रजापतिः तपसाराधयामास कमलाकान्तमीश्वरं स्वामिनारायणाय स्वाहा। तस्मै प्रसन्नो भगवान् वरं दातुमिहाययो तपसातिकृशाङ्गत्तं स ददर्श प्रजापतिं स्वामिनारायणाय स्वाहा। तादृक्तदर्शनादत्र न्यपतन्नश्रुबिन्दवः विष्णोस्तेनास्ति विख्यातम् इदं बिन्दुसरोवरं स्वामिनारायणाय स्वाहा। कर्दमादेवहूत्यां च कपिलोऽपि महामुनिः अत्रैव जज्ञे यः प्राह साङ्ख्यज्ञानं निजप्रसूं स्वामिनारायणाय स्वाहा। प्राप्ता सिद्धदशामत्र देवहूतिस्ततो जनाः तेन सिद्धपदं प्रोक्तं क्षेत्रमेतन्महर्षिभिः स्वामिनारायणाय स्वाहा। यद्यतीर्थं भवेद् भूमौ तस्य यथाविधि सेवनास्याद्यथोक्तं वे फलं पुंसां न चान्यथा स्वामिनारायणाय स्वाहा। अश्रद्धधानः पापात्मा नास्तिकोच्छिन्न संशयः हेतुनिष्ठश्च पञ्चैते न तीर्थफलभागिनः स्वामिनारायणाय स्वाहा। कामं क्रोधं च लोभं च योजित्वा तीर्थमाविशेत् न तेन कश्चित् प्राप्तं तीर्थाभिगमनात् भवेत् स्वामिनारायणाय स्वाहा। यस्य हस्तौ च पादौ च जिह्वा शिष्णुमनस्तथा संयतं स्यात् तपो विद्या स तीर्थफलमश्नुते स्वामिनारायणाय स्वाहा। यो कोपो न मलमतिः सत्यवादी दृढव्रतः आत्मोपमश्च भूतेषु स तीर्थफलमश्नुते स्वामिनारायणाय स्वाहा। तीर्थे कार्योश्चोपवासः क्षौरं श्राद्धं सपिण्डकं विप्राश्च साधवो भोज्या देयं दानं यथा धनं स्वामिनारायणाय स्वाहा। तत्र क्षौरं तु व्रतिभिर्वर्णिभिर्जीवदम्बकैः नियतक्षौरकालेश्च कारणीयं न योगिभिः स्वामिनारायणाय स्वाहा। नारिभिः पतिपत्नीभिः कारणीयं न तत्तथा दिग्मासाभ्यन्तरे चापि तत्तीर्थे पुनरागमे स्वामिनारायणाय स्वाहा। येषु तीर्थेषु ये विप्रा भोज्यः पूज्यास्त एव च तेषां परीक्षणं तत्र कर्तव्यं नेव सर्वथा स्वामिनारायणाय स्वाहा। देवता यत्र या मुख्या शक्त्या कार्यं तदर्चनं वासो भूषण नैवेद्य फलपात्रधनादिभिः स्वामिनारायणाय स्वाहा। दरिद्रस्त्वाचरे तीर्थे भगवन् मन्दिरे स्वयं सम्मार्जनोपलेपादि साधु शुश्रूषणं तथा स्वामिनारायणाय स्वाहा। महापूजाफलं तेन सर्वदानफलं तथा सदुप्राप्नोति पुरुषः श्राद्धादेश्च न संशयः स्वामिनारायणाय स्वाहा। पुण्यतीर्थेषु यत्कर्म मानवे हि क्रियते जनः सहस्रगुणितं तद्धि जायते नात्र संशयः स्वामिनारायणाय स्वाहा। कृतं तीर्थेष्वल्पमपि यत्पुण्यं तद्विवर्धते
तथैव पापकर्मापि वृद्धिमाप्नोति देहिनां स्वामिनारायणाय स्वाहा अन्यत्र यत्कृतं पापं तीर्थे तत्तु विनश्यति तीर्थकृतं तु यद् पापं व्रज्रलेपायते हि तत् स्वामिनारायणाय स्वाहा तीर्थे कृतानां पापानां प्रायश्चित्तेन शोधनं न जायते तोत्र भक्ताः स्थातव्यं नियमैः सह स्वामिनारायणाय स्वाहा शारीरं नियमं प्राहुर्ब्राह्मणा मानुषं व्रतं मनोविशुद्धिं देवं च द्वयं रक्षेतु तीर्थकृत् स्वामिनारायणाय स्वाहा यो लुब्धः पिशुनः क्रूरो दाम्भिको विषयात्मकः सर्वतीर्थेष्वपि स्नातः पापो मलिन एव सः स्वामिनारायणाय स्वाहा न शारीरमलत्यागात् पुमान् भवति निर्मलः मानसे तु मले त्यक्ते भवन्त्यत्यन्त निर्मलः स्वामिनारायणाय स्वाहा विषयेष्वति संरागो मनसो मलमुच्यते तेष्वेवाति विरागोऽस्य नैर्मल्यं समुदहृतं स्वामिनारायणाय स्वाहा येर्येस्तीर्थे कृतं पापं नरास्ते ते पिशाचतां डाकिनी शाकिनी भावं प्राप्तः सन्ति च योषितः स्वामिनारायणाय स्वाहा तेऽत्र तीर्थकृतां छिद्रं पश्यन्त्येव दिवानिशं दोषमप्यल्पकं दृष्ट्वा सद्यत्तेषु विशन्ति च स्वामिनारायणाय स्वाहा पुमांसः कामयन्ते स्त्रीः स्त्रियः पुंसश्च तद्वशात् धनलाभे च हिंसायां प्रवर्तन्ते च ते ततः स्वामिनारायणाय स्वाहा इत्थं तीर्थे महाविघ्ना वसन्तीत्यत्र दुष्कृतात् पीतैः संयमैरेव स्थातव्यं मत्समाश्रितैः स्वामिनारायणाय स्वाहा स्त्रीणां निरीक्षणात् स्पर्शान् नर्मक्ष्वेल्यादिभिस्तथा क्षीयते सुकृतं पुंसां तीर्थेषु विदुषामपि स्वामिनारायणाय स्वाहा एवं स्त्रीणां च सुकृतं परपुंवीक्षणादिना नश्यत्ततस्तैस्ताभिश्च नियम्यानीन्द्रियाणि हि स्वामिनारायणाय स्वाहा क्रोधश्च सर्वदा जेयस्तीर्थेषु तु विशेषतः अन्यथा सुकृतं सोऽपि भस्मसात् कुरुते नृणां स्वामिनारायणाय स्वाहा आपत्कालं विना विप्रेर्ग्राह्यो नैव प्रतिग्रहः तीर्थेषु तु विशेषेण तपस्तेजो हरो हि सः स्वामिनारायणाय स्वाहा न भाषिणीयमनृतं पुंसा तीर्थविचारिणा भेतव्यं जीवहिंसायाः सर्वथा पापकर्मणः स्वामिनारायणाय स्वाहा स्वनित्यकर्मणा विष्णोरर्चा श्रवणकीर्तनैः स्मरणेन च दानाद्यैरहर्नेयं न चान्यथा स्वामिनारायणाय स्वाहा इत्थं कुर्युर्हि ये लोके तीर्थयात्रां तु मानवाः तेषां भवेत् तीर्थफलं नान्येषामिति निश्चयः स्वामिनारायणाय स्वाहा सुव्रत उवाच स्वामिनारायणाय स्वाहा भक्तास्त इत्थं हरिणा शिक्षितास्तद्वचो नृप तथेति जगृहुः प्रीत्या द्राक्ता दृग्वर्तना अपि स्वामिनारायणाय स्वाहा तत्राखिलं तीर्थविधिं विहाय स्वयं विधिज्ञः सह भक्तसङ्गे आनन्दयन् ध्वनिमानवोघा नूपाययो विष्णुनगरं मुनीशः स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रे धर्मशास्त्रे द्वितीयप्रकरणे सिद्धपुरक्षेत्रे तीर्थविद्युपदेशनामा 40 स्वामिनारायणाय स्वाहा। अथ द्वितीयप्रकरणे 41 सुव्रत उवाच स्वामिनारायणाय स्वाहा। सनतिनुति परे पुरार्थितः स्वेर्हरिरधुनेति किलेत्यथो निशम्य वटनगरजनैः सहाभिजग्मुः सपदि च विष्णुनगरौ कसो जनास्तं स्वामिनारायणाय स्वाहा। अधिकतरदयालुतां प्रभोस्ते निजहृदयेषु विदन्त एव तस्य निजजनवृतवेगिसैन्धवस्थं पथि ददृशुस्तमशेषभक्तबन्धुं स्वामिनारायणाय स्वाहा। प्रणम्य तं भूरिमुदपुरं ते सहाययुस्तेन नराधिपस्वं वादित्रघोषैश्च विचित्रगीतैर्धरामराणां सह वेदघोषैः स्वामिनारायणाय स्वाहा। विधाप्य तस्योचितवेश्मवासं सहानुगस्याथ उदेव चक्रुः यथार्हमातिथ्यमवापुरेते ये तत्फलं स्वीयमनोरथस्य स्वामिनारायणाय स्वाहा।
सूर्यशर्मा मौतिकश्च वनमाल्याद्युमस्तथा अमूल्याश्चामिरामाद्यास्तमसेवन्त वाडवः स्वामिनारायणाय स्वाहा पीताम्बरो गणेशश्च पुञ्जश्चेलादयो परे भक्तः शुश्रूषणं तस्य चक्रुस्सह मुनिर्मुदा स्वामिनारायणाय स्वाहा दुर्लभाचोज्ज्वला ज्येष्ठा यद्योदय कुमारिका सुवर्णायति निज्ञाना पुंस्या धनवती तथा स्वामिनारायणाय स्वाहा शृङ्खला प्रमुखाश्चान्या योषा धर्मस्थिता हरिं परिचेरुरति प्रीत्या जनाश्च शतशो परे स्वामिनारायणाय स्वाहा नवीन वस्त्रभूषाभिर्बहुभिश्चदनैः प्रभुं भक्ता आनचूरखिला गन्धपुष्पादिभिश्च तं स्वामिनारायणाय स्वाहा ब्राह्मणान् तर्पयामास तत्र स्वामी सहस्रशः तथैव वटपूर्याञ्च पक्वान् निर्विविधैर्नृप स्वामिनारायणाय स्वाहा लड्डुकैर्मौतिकाख्यैश्च कंसारे धृतपूरकैः संयावपायसापूपैः शुष्कुलिखाजकादिभिः स्वामिनारायणाय स्वाहा नानाविधैर्व्यञ्जनैश्च शर्कराम्रसादिभिः तोषयन् सद्विजान् सम्यक् सद्धर्मं चाप्यतिष्ठिपत् स्वामिनारायणाय स्वाहा सार्धमासद्वयं हितं भोजयामास वाडवान् रथयात्रोत्सवं भूरि सम्भारेणाकरोच्चसः स्वामिनारायणाय स्वाहा जना श्रीनगरस्थास्तम् अथैत्य प्रार्थयन् भृशं स्वपुरागमनायैव तानुवाच तदा हरिः स्वामिनारायणाय स्वाहा जन्माष्टम्युत्सवं कर्तुं तत्र यास्याम्यहं स्वयं साम्प्रतं स्वपुरं यातेत् युक्तास्ते तु ययुर्नृप स्वामिनारायणाय स्वाहा सभायां प्रत्यहं वार्ता अपराह्णे तथा निशि एकान्तधर्मसम्बन्धाश्चकार सुखदा नृणां स्वामिनारायणाय स्वाहा आषाढशुक्लदशमी प्रदोषे जनसंसदि महासनस्थो भगवान् प्राह भक्तानिदं वचः स्वामिनारायणाय स्वाहा एकादश्यः श्व आरभ्य चातुर्मास्यमुपागतं तप एवात्र कर्तव्यं यथा शक्त्यखिलैर्जनाः स्वामिनारायणाय स्वाहा जना ऊचुः स्वामिनारायणाय स्वाहा किद्रिक्तपोत्र भगवन् कर्तव्यं मानवैर्भुवि वक्तुमर्हसि तच्च त्वं धर्मवर्त्म प्रवर्तकः स्वामिनारायणाय स्वाहा श्रीनारायणमुनिर्वाच स्वामिनारायणाय स्वाहा चातुर्मास्ये तपः कार्यं जना यत्तद्ब्रवीम्यहम् इन्द्रियाणां च मनस एकाग्र्यं परमं तपः स्वामिनारायणाय स्वाहा एकाग्र्यं वासुदेवे तु पूष्टानां स्वेप्सिते रसैः नेन्द्रियाणां भवेत् तस्मात् कार्यं विषयवर्जनं स्वामिनारायणाय स्वाहा ऐन्द्रियेषु रसेष्वेको जिह्व्यो मुख्यो रसो मतः प्रयत्नतः स जेतव्य उपवासैस्तपस्यता स्वामिनारायणाय स्वाहा चक्रिरे चतुरो मासान् उपवासानतोऽखिलः प्राचीनाः पुरुषाश्चाद्य केचित् कुर्वन्ति योगिनः स्वामिनारायणाय स्वाहा तथा कर्तुं शक्यं हि कलावत्राखिलैर्नरैः फलाहारः पयः पानं कार्यं वैकान्नमत्र तत् स्वामिनारायणाय स्वाहा शाकत्यागोऽथवा कार्यः शाकाहारोऽथवा नृभिः दधिप्राशस्तीलप्राशो द्रुतत्यागश्च सद्व्रतं स्वामिनारायणाय स्वाहा वर्ज्यं च श्रावणे शाकं दधि भाद्रपदे तथा दुग्धमाश्विनमासे च द्विदलं मासि कार्तिके स्वामिनारायणाय स्वाहा वृताङ्कं च कलिगं च मूलकं च कदाचन चातुर्मास्ये नेव भक्ष्यं त्रिवर्णिकजनेन तु स्वामिनारायणाय स्वाहा गोदानं वा स्वर्णदानम् अन्नदानं तथान्वहं यथाशक्ति विधातव्यं गृहस्थिर्दम्भवर्जितं स्वामिनारायणाय स्वाहा धारणापारणाख्यं च व्रतं श्रेष्ठमहोदितं गृहीभिस्त्यागिभिस्तस्तु कर्तुं शक्यं महाफलं स्वामिनारायणाय स्वाहा अवश्यमेतत् कर्तव्यं यौवने व्रतमुत्तमं पुरुषैरपि नारीभिर्विधवाभिर्विशेषतः स्वामिनारायणाय स्वाहा व्रताङ्गभूता नियमा ब्रह्मचर्यादयोऽखिलः पालनीयः प्रयत्नेन श्रम एवान्यथा भवेत् स्वामिनारायणाय स्वाहा कर्तृशक्तिमपेक्ष्यैव चातुर्मास्ये व्रतानि तु पुराणे बहुधोक्तानि सन्ति कार्याणि तानि वा स्वामिनारायणाय स्वाहा सकामेर्वापि निष्कामेश्चातुर्मास्य व्रतानि तु
स्वस्वशक्त्यनुसारेण कर्तव्यानि प्रयत्नतः स्वामिनारायणाय स्वाहा सकामाः प्राप्नुवन्त्येव तत्तत्फलमसंशयम् निष्कानां भवत्येव वासुदेव प्रसन्नता स्वामिनारायणाय स्वाहा अन्ते व्रतानां समनुष्ठितानां सन्तर्पणं विप्रसतां स्वशक्त्या विधेयमर्चा सहितं मुरारेस्तेनेव सर्वं फलमाप्यते वै स्वामिनारायणाय स्वाहा इति श्रीमत्सत्सङ्गीजीवने नारायणचरित्रधर्मशास्त्रे द्वितीयप्रकरणे विष्णुकरवटनगरयोर्ब्राह्मणभोजनानन्दवर्णन नाम 41 स्वामिनारायणाय स्वाहा। अथ द्वितीये प्रकरणे 42 श्रीनारायणमुनिरुवाच स्वामिनारायणाय स्वाहा व्रतान्युक्तानि सामान्याद् अथ वः कथये जनाः कर्तव्यानि विशेषेण मदीयैर्विधिपूर्वकं स्वामिनारायणाय स्वाहा आषाढशुक्लैकादश्यां चातुर्मास्यव्रतस्य तु आदितो नियमो ग्राह्यः श्रीकृष्णप्रतिमान्तिके स्वामिनारायणाय स्वाहा अथवा कृष्णभक्तस्य स्वधर्मदृढसंस्थितेः पूरतो नियमो ग्राह्यः प्रातः स्नात्वेशतुष्टये स्वामिनारायणाय स्वाहा इदं व्रतं मया देव गृह्यते तव सन्निधौ निर्विघ्नं सिद्धिमायातु प्रसादात् तव केशव स्वामिनारायणाय स्वाहा गृहीतेऽस्मिन् व्रते देव पञ्चत्वं यदि मे भवेत् तदा तदस्तु सम्पूर्णं प्रासादात् इति रयेत् स्वामिनारायणाय स्वाहा एवं सम्प्रार्थ्य गोविन्दम् आरभेत व्रतं शुचिः रक्षन् व्रताङ्गनीयमान् पुमान् स्त्री च यथोचितं स्वामिनारायणाय स्वाहा स्वभर्तुराज्ञया कार्यं व्रतं सधवयोषिता न स्वातन्त्र्येण कर्तव्यं विधाय कलहं गृहे स्वामिनारायणाय स्वाहा अनुसृत्य स्वाधिकारं गृहीभिस्त्यागिभिस्तथा गृहीतव्यं व्रतं प्रीत्या पाल्यं तच्च निरन्तरं स्वामिनारायणाय स्वाहा प्राप्तायां क्वाप्यापदी तु देशकालानुसारतः वर्तितव्यं यथाशक्ति कृष्णः सर्वमवेति यत् स्वामिनारायणाय स्वाहा श्रीभागवत प्रमुख पुराणस्यानुवासरं कर्तव्यं श्रवणं नित्यं कीर्तनं वापि पाठनं स्वामिनारायणाय स्वाहा श्रवणे वाचकः पूज्यो व्रतान्ते निजशक्तितः ब्राह्मणाः साधवश्चार्च्या भोजनीयाश्च सादरं स्वामिनारायणाय स्वाहा कीर्तने पाठने चापि महापूजा रमापतेः अन्ते कार्यं साधु विप्राभ्यर्चनादि च सिद्धिदं स्वामिनारायणाय स्वाहा व्रतत्रयमिति प्रोक्तं पुण्यं कर्तव्यमादरात् दशमस्कन्धमात्रस्य श्रवणादिव्रतं तथा स्वामिनारायणाय स्वाहा कृष्णाभ्यर्चा यथा लब्धे स्त्रीकालं सुपचारकैः कार्येति व्रतमस्यान्ते महापूजादिपूर्ववत् स्वामिनारायणाय स्वाहा कृष्णस्तोत्रसहस्राख्य पाठः कृष्ण प्रदक्षिणा कृष्णाय साष्टाङ्गनतिः स्वशक्त्येनिति व्रतानि च स्वामिनारायणाय स्वाहा शतादिसङ्ख्यया मालावर्तनं कृष्णमन्त्रतः प्रतिघस्रं यथाशक्ति व्रतमेतत्परं मतं स्वामिनारायणाय स्वाहा अन्ते त्वेषां यथाशक्ति कृष्णस्य महदर्चनं तद्भक्तपूजाथ जपे हविर्होमापि चाधिकः स्वामिनारायणाय स्वाहा वैष्णवानां समर्चा च प्रत्यहं चन्दनादिभिः तद्भोजनं स्वशक्त्या वा सदन्यैरिति च व्रते स्वामिनारायणाय स्वाहा अन्तेर्नयोर्महापूजा सर्वेषां कृष्णसेविनां यथार्हवस्त्रैः पात्रैश्च प्रीणनं भोजनादिभिः स्वामिनारायणाय स्वाहा कामस्य च क्रुधो नित्यम् अनृतस्य च वर्जनं बुद्धिपूर्वप्राणिहिंसा वर्जनं सर्वथान्वहं स्वामिनारायणाय स्वाहा पालनं ब्रह्मचर्यस्य त्यजनं चाप्यहं मतेः स्नेहस्य चेक्षवस्थास्य वर्जनं लवणस्य च स्वामिनारायणाय स्वाहा व्रतान्येतानि कार्याणि युक्तानि हरिपूजया पृथक् पृथक् यथाशक्ति भवन्ति हरितुष्टये स्वामिनारायणाय स्वाहा एतेषां तु समाप्तो स्यात् त्यागिनां कृष्णसेविनां समर्हणं सविनयनं वाससद्भोजनादिभिः स्वामिनारायणाय स्वाहा प्राधान्येन मयोक्तानि व्रतान्येतानि सद्धियः
કૃષ્ણ સંબંધી ધર્મો યસ્તદ્વ્રતમ મે પરમ મતમ સ્વામિનારાયણાય સ્વાહા. પુરાણી દિશ્વથોક્તાની કામ્યાન્યપી વ્રતાની તુ નાતિ પ્રેષ્ઠાની મેતાની તુચ્છાલ્પ ફલદત્વતઃ સ્વામિનારાયણાય સ્વાહા. વિષયાસક્ત ચિત્તાનામ ગ્રામ્યાણામ તન્નિવૃત્તયે યથા તદ્રુચિ શાસ્ત્રમ તુ તાની વક્તિ હિતાવહમ સ્વામિનારાયણાય સ્વાહા. કુસંગ દોષતસ્તત્ર સજ્જન્તે કામુકા નરઃ તતોલ્પ ફલમાપ્યતે યાત્યન્તે સંસ્કૃતિમ કિલ સ્વામિનારાયણાય સ્વાહા. પશુપુત્ર ધન સ્ત્રીયાદિ સુખમ પ્રારબ્ધ કર્મણઃ ભવતીત્યેવ નિશ્ચિત્ય શ્રમયન્તિ ન તદ્બુધાઃ સ્વામિનારાયણાય સ્વાહા. કૃતેન કર્મણા યેન ભગવાંસ્તજ્જનાસ્તથા પ્રિયેરંતસ્તત્પ્રયત્નેન કર્તવ્યમ સ્વહિતેચ્છુના સ્વામિનારાયણાય સ્વાહા. ચાતુર્માસ્ય વ્રતમ યોત્ર યથાશક્ત્યપી નાચરેત સમૃતો નિરયાન ભુક્ત્વા કીટયોનિષુ જાયતે સ્વામિનારાયણાય સ્વાહા. મદીયેસ્તુ વિશેષેણ વ્રતેષુક્તેષુ સુવ્રતઃ અવશ્યમેવેકત મમ અપી કાર્યમ વ્રતમ દ્રઢમ સ્વામિનારાયણાય સ્વાહા. કાર્તિકે શુક્લ પક્ષેથ દ્વાદશ્યામ શક્તિતોર્ચનમ વિધાય કૃષ્ણસ્ય તતસ્તન્નિવેદ્યમ તદગ્રતઃ સ્વામિનારાયણાય સ્વાહા. ઇદં વ્રતમ મયા દેવ કૃતમ ત્વત્પ્રિયતે પ્રભો ન્યૂનમ સંપૂર્ણતામ યાતો તેન તુષ્ટો ભવેર્મયી સ્વામિનારાયણાય સ્વાહા. એવં સમાપ્ય નિયમં સાધુ વિપ્રાદિ ભોજનમ વિધાપ્ય પારણામ કુર્યાદ ઇષ્ટૈઃ સહ મુદાવ્રતી સ્વામિનારાયણાય સ્વાહા. યે પાલયન્તિ મનુજાનિયમાનિ હેતાન સત્શાસ્ત્ર સાધુ વિહિતા જનતા હિતાય તે યાન્તિ નૂનમિહ ભૂરિયશોતિ શુદ્ધિમ અંતે સુખમ ચ પરમં પરમાત્મધામ્ની સ્વામિનારાયણાય સ્વાહા. इति श्रीमत्सत्संगी जीवने नारायण चरित्र धर्मशास्त्रे द्वितीय प्रकरणे विष्णुनगरे चातुर्मास्य व्रत विधि निरूपण नाम 24 स्वामिनारायणाय स्वाहा. વર્ણિવેશરમણીયદર્શનમ મંદહાસરુચિરાનનાંબુજમ પૂજિતમ સુરનરોત્તમેર્મુદા ધર્મનંદનમહં વિચિંતયે. ઓમ શ્રી કૃષ્ણાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ नमः. શ્રી વાસુદેવાય નમઃ. ओम श्री स्वामिनारायणाय नमः. ઓમ શ્રી નરનારાયણાય નમઃ. ओम श्री स्वामिनारायणाय स्वाहा. ઓમ શ્રી પ્રભવે નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. ભક્તિધર્માત્મજાય નમઃ. ओम श्री स्वामिनारायणाय स्वाहा. ઓમ શ્રી અજન્મને નમઃ. ओम श्री स्वामिनारायणाय स्वाहा. ઓમ શ્રી કૃષ્ણાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. નારાયણાય નમઃ. ओम श्री स्वामिनारायणाय स्वाहा. ઓમ શ્રી હરયે નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી હરિકૃષ્ણાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી ઘનશ્યામાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી ધાર્મિકાય નમઃ. ओम श्री स्वामिनारायणाय स्वाहा. ઓમ શ્રી ભક્તિનંદનાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. બ્રતધરાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. શુદ્ધાય નમઃ. ओम श्री स्वामिनारायणाय स्वाहा. ઓમ શ્રી રાધાકૃષ્ણેષ્ટદેવતાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી મરુત્સુતપ્રિયાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. કાલભૈરવાદ્યતિભીષણાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. દેવેન્દ્રિયાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. જીતાહારાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. તીવ્રવૈરાગ્યાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી આસ્તિકાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી યોગેશ્વરાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી યોગકલાપ્રવૃત્તये નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી ધૈર્યવતે નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી જ્ઞાનિને નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી પરમહંસાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી તીર્થકૃતે નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી તીર્થિકાર્ચિતાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. ક્ષમાનિધે નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. સુદોનિદ્રાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ स्वाहा. શ્રી ધ્યાનિષ્ઠાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. તપઃપ્રિયાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. સિદ્ધેશ્વરાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. સુતંત્રાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. બ્રહ્મવિદ્યાપ્રવર્તકાય નમઃ. ओम श्री स्वामिनारायणाय ઓમ શ્રી स्वाहा. પાષંડોચ્છેદનપટવે નમઃ.
ओम श्री स्वामिनारायणाय स्वाहा स्वस्वरूपाचल स्थिते नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा प्रशांत मूर्तये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्दोषाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सुरगुरुवादिमोहनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कारुण्यनयनाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा उद्वार्त प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री महाव्रताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री साधुशीलाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साधु विप्र प्रपूजकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अहिंसा यज्ञ प्रस्तोत्रे नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साकार ब्रह्म वर्णनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामी नारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री स्वामिने नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री काल दोष निवारकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्शास्त्र व्यसनाय नमः ओम श्री स्वामिनारायणाय स्वाहा सत्य समाधि स्थितिकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कृष्णार्चा स्थापन कराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री कौलद्विषे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कलितारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री प्रकाश रूपाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्दम्भाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा सर्वजीव हितावहाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्ति संपोषकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वाग्मिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री चतुर्वर्ग फलप्रदाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री निर्मत्सराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवर्मणे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री बुद्धिदात्रे नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री अतिपावनाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा भद्रते नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री ब्रह्मधाम दर्शकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अपराजिताय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री आसमुद्रांत सत्कीर्तये नमः ओम श्री स्वामिनारायणाय स्वाहा संस्कृति मोचनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उदाराय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सहजानंदाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा साध्वी धर्म प्रवर्तकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री कंदर्प दर्प दलनाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री वैष्णव कृतकारकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पंचायतन सन्मानाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नैष्ठिक व्रत पोषकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा प्रगल्भाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री निस्पृहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्य प्रतिज्ञाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री भक्तवत्सलाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अरोषणाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री दीर्घदर्शिने नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा षडूर्मि विजयक्षमाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा निरंकृते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री अद्रोहाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री रुजवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सर्वोपकारकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री नियामकाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री उपशमस्थितये नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री विनयवते नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री गुरुवे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री जातवैरिणे नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा निर्लोभाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा महापुरुषाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा आत्मदाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा अखंडितार्ष मर्यादाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री व्यास सिद्धांत बोधकाय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री मनोनिग्रह युक्तिज्ञाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा यमदूत विमोचकाय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा पूर्णकामाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सत्यवादिने नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री गुणग्राहिणे नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री गतस्मयाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा सदाचार प्रियधराय नमः ओम श्री स्वामिनारायणाय स्वाहा ओम श्री पुण्य श्रवण कीर्तनाय नमः ओम श्री स्वामिनारायणाय ओम स्वाहा श्री सर्वमंगल सद्रूप नाना गुण विचेष्टिताय नमः ओम श्री स्वामिनारायणाय ओम श्री स्वाहा स्वामिनारायणाय स्वाहा ओम श्री स्वामिनारायणाय ओम स्वाहा श्री स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा स्वामिनारायणाय नमः ओम श्री स्वामिनारायणाय स्वाहा इति श्री जनमंगल नामावली समाप्ता। बोलो स्वामिनारायण भगवाननी जय। जय सद्गुरु स्वामी प्रभु जय सद्गुरु स्वामी सहजानंद दयाळु सहजानंद दयाळु बलवंत बहुनामी प्रभु जय सद्गुरु स्वामी चरण सरोज तमारा वंदु कर जोड़ी
પ્રભુ વંદુ કર જોડી, ચરણે શીશ ધરાથી, ચરણે શીશ ધરાથી, દુઃખ નાખ્યા તોડી, પ્રભુ જય સદગુરુ સ્વામી. નારાયણ નર ભ્રાતા, દ્વિજ કુળ તનુધારી, પ્રભુ દ્વિજ કુળ તનુધારી, પામર પતિત ઉધાર્યા, પામર પતિત ઉધાર્યા, અગણિત નર નારી, પ્રભુ જય સદગુરુ સ્વામી. નિત્ય નિત્ય નૌતમ લીલા, કરતાય અવિનાશી, પ્રભુ કરતાય અવિનાશી. 68 તીરથ ચરણે, 68 તીરથ ચરણે, કોટી ગયા કાશી, પ્રભુ જય સદગુરુ સ્વામી. પુરુષોત્તમ પ્રગટનું જે દર્શન કરશે, પ્રભુ જે દર્શન કરશે, કાળ કર્મથી છૂટી, કાળ કર્મથી છૂટી, કુટુંબ સહિત તરશે, પ્રભુ જય સદગુરુ સ્વામી. આયવસર કરુણા નિધિ, કરુણા બહુ કીધી, વાલે કરુણા બહુ કીધી. મુક્તાનંદ કહે મુક્તિ, મુક્તાનંદ કહે મુક્તિ, સુગમ કરી સીધી, પ્રભુ જય સદગુરુ સ્વામી. જય સદગુરુ સ્વામી, પ્રભુ જય સદગુરુ સ્વામી. સહજાનંદ દયાળુ, સહજાનંદ દયાળુ, બળવંત બહુ નામી, પ્રભુ જય સદગુરુ સ્વામી. બોલો સ્વામિનારાયણ ભગવાનની જય. अगर ये वीडियो आपको पसंद आया हो तो लाइक करें और शेयर करना मत भूलिए. सब्सक्राइब करें सरदार कथा चैनल को और बेल आइकॉन पर क्लिक करना मत भूलिए लेटेस्ट वीडियो सबसे पहले पाने के लिए.